नमः श्रीवर्धमानाय निर्धूतकलिलात्मने सालोकानां त्रिलोकानां यद्विद्यादर्पणायते। पंच परमेष्ठी भगवान की जय। देवादिदेव श्री 1008 ऋषभ देव भगवान की जय। परम पूज्य आचार्य प्रवर श्री विद्यासागर जी महाराज की जय। परम पूज्य आचार्य श्री समय सागर जी महाराज की जय। द्वादशांग जिनवाणी माता की जय। एक क्षण। हाँ, आचार्य गुरुवरः ग्रंथे लिखितवन्तः अहम् एकवारं पठामि इतः एकं पद्यम्। हाँ। पर घर में क्यों घुस रही, निज घर तज यह भीड़। पर नीड़ों में कब घुसा, पंछी तज निज नीड़। अर्थात पक्षी अपने घर को छोड़कर, अपने घोंसले को छोड़कर अन्य किसी के घोंसले में अर्थात नीड़ में नहीं जाता है, तो फिर यह मनुष्य ऐसा क्यों करता है। अर्थात मनुष्य या कोई भी प्राणी जो है वह परद्रव्य की ओर ही अपनी दृष्टि किए हुए है। तो आचार्य महाराज उसे आत्मदृष्टि की प्रेरणा देते हुए स्व की ओर स्वमुख होने की प्रेरणा करते हुए कह रहे हैं कि हे भाई, देख उन पक्षियों से प्रेरणा ले कि वे भी पराये नीड़ में नहीं रहते, तो तू क्यों बार बार पर की ओर दृष्टिपात करता है। आस्तु आगच्छन्तु वयं संस्कृतं पठामः, अभ्यासं कुर्मः। विगत कक्षायां वयं भूतकालिक क्रियापदानां प्रयोगं किञ्चित् ज्ञातवन्तः। यद्यपि तस्मिन् दिने काचित् त्वरा आसीत्, अतः विशिष्टम् अभ्यासं न कृतवन्तः। अद्य तस्य पूर्तिं करिष्यामः। हाँ, एकवारं वदामः भूतकालस्य रूपाणि। सर्वे वदन्तु। आसीत्, आसीत्, आस्ताम्, आस्ताम्, आसन्, आसन्, आसीः, आसीः, आस्तम्, आस्तम्, आस्त, आस्त, आसम्, आसम्, आस, आस्म, आस्म। आस्म। हाँ, मम प्रश्नः अस्ति, कश्चन अथवा काचन स्मरति वा एनं एतानि रूपाणि। किम् न वल्ली महोदय किमपि वदति वा, अत्र ध्वनिः आगच्छति। अस्तु, किसी को अगर स्मरण में है तो सुना सकते हैं ये। बोलू भैया। आम वदतु। आसीत्, आस्ताम्, आस, आसन, आसीः, आस्तम, आस्तम, आस्त, आसम, आस, आस्व, आस्म। आस्म। एवम् एवमेव वयं तत्र अग्रे चलित्वा अन्यानां क्रियापदानाम्, अन्येषां क्रियापदानां रूपाणि ज्ञातवन्तः। यथा अपठत्, अपठताम्, अपठन्, अपठः, अपठतम्, अपठत, अपठम्, अपठाव, अपठाम। एतस्य अभ्यासाय अहं तत् लेखितुं दत्तवान् आसम्, यत् 90+100 पुनः 20+100 इति अभ्यासः पूरणीयः। भवन्तु अनेके पूरयित्वा तत्र प्रेषितवन्तः इति प्रसन्नतायाः विषयः वर्तते। एकवारम् अस्य अपि रूपाणि वदामः, सर्वेपि मिलित्वा वदन्तु। अपठत्, अपठताम्, अपठन्, अपठः,
अपठः अपठ अपठतम अपठतम् अपठतम अपठत अपठत अपठम अपठम अपठम् अपठाव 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 अपठाम। अपठाम अपठाम हाँ, एवं वयं रूपाणि ज्ञातवन्तः। अद्य तस्य प्रयोगम् इतोपि वयं कुर्मः। अत्र प्रयोगाभ्यासं कुर्मः, तेन एतानि रूपाणि मस्तिष्के दृढीभविष्यन्ति। पश्यन्तु, अत्र लिखितमस्ति गम धातोः भूतकाले कथं प्रयोगः क्रियते। अगच्छत् अर्थात् पूर्वम् अगच्छत्, एषा क्रिया सम्पन्ना, इदानीं न भवति क्रिया, एतादृशः प्रयोगः अस्ति। तर्हि उदाहरणं लिख्यते अत्र, सः ह्यः विद्यालयं न अगच्छत्। हाँ, ह्यः इति पदमस्ति, अस्य कः अर्थः? सः वह कल विद्यालय नहीं आज ह्यः मीन्स आज दिनं, गतं दिनम् इति। अद्य कल मीन्स आज। हम्म तर्हि ह्यः इत्युक्ते गतदिनं, गतदिने सः विद्यालयं न ना अगच्छत्। आगच्छति। एवमेव एतौ छात्रौ ह्यः भ्रमणाय नगरम् अगच्छताम्। गच्छताम्। अगच्छताम्। ताः बालिकाः अपि परैरः भ्रमणाय मुम्बईनगरम् अगच्छन् अगच्छन्। अगच्छन् यतोहि बालिकाः बहवः सन्ति, बहुवचनं सन्ति, मुम्बईनगरम् अगच्छन्। एवमेव भाई साहब आप अकेले बोले ना, जब बाकी म्यूट कर ले ताकि हम अच्छे से समझ सके भाई साहब। अस्तु अस्तु, अहं करोमि। इतः सर्वान् अपि अहं मौनम् इति कृतवान्, तूष्णीं कृतवान्। यदि अपेक्षा भवति चेत् मौनं त्यक्त्वा वदन्तु। स्वागतं भवतां सर्वेषाम्। एवमेव किं त्वम् अपि ह्यः कुत्रचित् अगच्छः। त्वम् इति मध्यमपुरुषे अस्ति, यतः किं त्वमपि ह्यः कुत्र अगच्छः, कुत्रचित् अगच्छः। आम्, सः वदति, अहं तु गृहे एव आसम्, कुत्रचिदपि न अगच्छम्। अहम्, अथवा मम विषये प्रश्नं कुर्वन्ति चेत् अहं वक्तुं शक्नोमि, अहं गतदिवसे मुनिराजानां दर्शनाय जयपुरम् अगच्छम्। एवं युवां कुत्र अगच्छतम्, युवां कुत्र अगच्छतम्। पुत्रं वदति, आवां गंगास्नानाय प्रयागम् अगच्छाव, आवां तीर्थदर्शनाय सम्मेदशिखरम् अगच्छाव। एवमेवं वक्तुं शक्यते। यूयं कुत्र, इदानीं प्रश्नं भविष्यति, कः वदिष्यति उत्तरं यूयम् इत्यनेन सह? आं वदतु मंजु महोदय, अभिलाष महोदय भवती वदतु। अगच्छत् अगच्छत् यूयं कुत्र अगच्छत्। अगच्छत अगच्छतम् आएगा भैया। न न न, यूयं, यूयम् अस्ति खलु, बहुवचनम् अस्ति अत्र। अच्छा हाँ अगच्छत इति। अस्तु, स्पष्टं भवेत्। अगच्छत् इति उच्चारणेन प्रथमपुरुषस्य एकवचनस्य सूचना भवति। अगच्छत् इति कथनेन प्रथमपुरुष एकवचनस्य सूचना भवति, अतः अत्र अगच्छत एवं वक्तव्यम्। विसर्गः नास्ति, अहं विसर्गं न वदामि, अगच्छतः इति न वदामि, अगच्छत इति अकारान्तं ध्वनि कर्तव्या। एवं वयं वाराणसीम् अगच्छाम, वयं वाराणसीम् अगच्छाम। पुनः भवान् कदा अगच्छत्, प्रश्नः करोति सः, प्रश्नं करोति, भवान् कदा अगच्छत्। अत्र वक्तुम् इच्छामि एकं, कस्यापि धातोः ज्ञानाय तस्य नववाक्य प्रयोगं करणीयम्। अर्थात 9 वाक्य आप बना करके उसका एक बार मन में अथवा अवश्य बोलें। जब कभी भी आपको अभ्यास ऐसा भी दिया जाएगा भी आगे कि आपको कोई धातु दी जाएगी, उसके वर्तमान काल के 9 वाक्य बोलिए, भूतकाल के 9 वाक्य बोलिए, आज्ञा काल के 9 वाक्य बोलिए। एवं कार्यं दास्यामि, तेन किं भविष्यति, अहम् एकं प्रयोगं कृत्वा अत्र वदामि। अत्र गम धातोः भूतकाले प्रयोगं करोमि। अस्तु, बालकः ह्यः विद्यालयम् अगच्छत्, भवन्तौ ह्यः कुत्र अगच्छताम्।
ते सर्वे गतदिवसे जयपुरम् अगच्छन्। त्वम् अथवा किं त्वं गृहम् अगच्छः अथवा त्वं कुत्र अगच्छः इति। एवमेव युवां कुत्र अगच्छतम्, यूयं कुत्र अगच्छत। अहं जयपुरम् अगच्छम्, अहं तीर्थस्थलम् अगच्छम्, अहं रविवासर आसीत् अतः कार्यालयं न अगच्छम्, अहं कार्यालयं न अगच्छम्, विद्यालयं न अगच्छम्। तो एवं वक्तुं शक्यते। अगच्छाव तर्हि आवां गतदिवसे देवालयम् अगच्छाव। वयं गतदिवसे नदीतीरम् अगच्छाम। इदानीं तु वर्षा भवति, बहुवृष्टिः भवति, अतः सर्वेपि प्रायः निर्झर स्थानं गच्छन्ति। निर्झर इत्युक्ते झरना। अस्तु, तर्हि सर्वे प्रायः कुत्र गच्छन्ति? निर्झर स्थलं गच्छन्ति। यत्र कुत्रापि पार्श्वे निर्झरः भवति तत्र गच्छन्ति। एवं दृश्यते चित्राणि वाट्सएप मध्ये आगच्छन्ति। गतदिवसे कुत्र कुत्र गतवत्यः गतवन्तः वा, एवम्। आम्, एवमेव पश्यन्तु। अपठत्, अपठताम्, अपठन् इत्यस्य अभ्यासः अस्ति। नाम वदामि क्रमशः, वाक्यं वक्तव्यं। पञ्चवाक्यानि वदन्तु। सर्वप्रथम उपरि नाम आगच्छति अनसिंहतः रेवती जैन महोदया। जय जिनेन्द्र भ्राता। आम्। मैंने अभी अभी क्लास ज्वाइन किया है। 5-6 दिन से मेरी तबीयत भी नहीं थी अच्छी, तो मुझे ये कुछ समझ में नहीं आ रहा क्या करना है। अस्तु, तर्हि अन्यैः प्रयासं कर्तव्यमस्ति। वदिष्यति अत्र द्वितीयस्थले अस्ति, अभिलाषा महोदय अस्ति लिखितं नाम। कृपया वदतु अभिलाषा महोदये। बालकः कथाम् अपठन्। भवान् समाचारपत्रम् अपठत्। सीता निबन्धम् अपठत्। तौ श्लोकान् अपठताम्। एवम्, अपठताम्, शोभनं। पञ्चवाक्यानि जातानि। इदानीं विलास महोदय। जयतु जिनेन्द्र। जयतु जिनेन्द्रः। सीता निबन्धम् अपठत्। तौ श्लोकान् अपठताम्। भवत्यो ग्रन्थम् अपठताम्। पञ्चवाक्यानि वक्तव्यानि। तौ व्याकरणम् अपठताम्। ते बालिके काव्यम् अपठताम्। अस्तु, अग्रे वदिष्यति विजया महोदया। जी, प्रणाम करती हूँ भाई साहब। सह सूचनाम् अपठत्। सा शास्त्रम् अपठन्। अपठत्, सा इति स्त्रीलिङ्गे अपठत्, एका अस्ति। हाँ हाँ, अपठत्। तः विज्ञानम् अपठताम्। ठीक न, ताः बहुवचनमस्ति, अतः अपठन्। तः विज्ञानम् अपठन्। भवन्तः व्याकरणम् अपठताम्। अपठन्, अत्रापि भवन्तः, भवान्, भवन्तौ, भवन्तः एवं भवति। तो अपठन आएगा। हाँ, भवन्तः व्याकरणम् अपठन्। अपठन्, एवं शोभनम्। अग्रे वदति अत्र श्यामल महोदया। क्षमा करना भैया जी, मैं भी नहीं आज बता पाऊंगी। एवं वा, नास्ति चिन्ता। अन्यत् किं नाम अभ्यासं करोतु। दिल्लीतः अस्ति नीना महाभागा। जय जिनेन्द्र भ्रातः। एते महिले पत्रम् अपठताम्। एताः वृद्धाः स्तोत्रम् अपठन्। छात्रौ कादम्बरीम् अपठताम्। शोभनम्। अस्यां कक्षायां
रुचि महोदय अस्ति वा मुम्बईतः? नास्ति। सा पुस्तकं तु आहूतवती। मम निवेदनम् एवम् अस्ति, यद्यपि पुस्तकं तादृशं निर्मितम् अस्ति यत् भवन्तः स्वाध्यायरूपेण पठन्ति चेदपि ज्ञानं भवति, तथापि अहं वक्तुम् इच्छामि यत् गुरोः महत्त्वं सर्वथा भवति एव। अहम् एकं श्लोकं पूर्वम् उक्तवान्, आचार्यात् पादमादत्ते, अर्थात सर्वप्रथम आचार्य माध्यमेन गुरु माध्यमेन एव ज्ञानस्य शुभारम्भः भवति। अग्रे गत्वा वयं सर्वे विशिष्टं कर्तुं शक्नुमः। अत्र अस्यां कक्षायां मम कथनस्य तात्पर्यमेवम् अस्ति यत् केवलं पठनमात्रेण भाषा न आगच्छति, तदर्थं भाषणम् अपेक्षितम् अस्ति। यदि गृहे पुस्तकं पठ्यते, अभ्यास रूपेण पूर्यते, उत्तराणि तत्र मिलित्वा आगमिष्यन्ति, तत्र नास्ति दोषः। परन्तु यदि भाषा मुखे न आगच्छति तर्हि वयम् अपूर्णाः एव भविष्यामः। अहम् एकम् अनुभवं वक्तुम् इच्छामि। मम कक्षायां तत्र द्विविधाः छात्राः भवन्ति। अस्माकं विद्यालये केचन छात्राः संस्कृतं स्वीकुर्वन्ति तृतीयभाषारूपेण, केचन उर्दू भाषां स्वीकुर्वन्ति। तत्र मम कक्षायां दशमकक्षायाम् एकः छात्रः आसीत्, सः मां चैलेंज इति कृतवान्। अहं तत्र हिंदी भाषां कदाचित् वदामि स्म। सः मां चैलेंज कृतवान्, भोः भवान् संस्कृत अध्यापकः अस्ति, संस्कृतेन वदतु। तस्य भाषा कदाचित् शोभना न आसीत्। अहम् उक्तवान्, भवान् कः? सः तु उर्दू छात्रः आसीत्। सः उर्दू कक्षायामपि न गच्छति, यतोहि उर्दू शिक्षकः नासीत् तस्मिन् दिने। परन्तु सः वदति, आङ्ग्लशिक्षकेण आङ्ग्ले वक्तव्यं, हिंदी शिक्षकः हिन्द्यां वदति, भवान् संस्कृतं कथं न वदति, संस्कृतशिक्षकः अस्ति। तदानीम् अहं प्रयोगं कृतवान्, संस्कृतरूपेण तत्र पाठितवान्। मम छात्राः अभ्यस्ताः अपि आसन्, अतः ते गृहीतवन्तः। सोऽपि अनन्तरं बहु प्रसन्नः जातः। सः उक्तवान्, महोदयः भवान् धन्यः, संस्कृतेन वदति, अस्माकं महोदय तु उर्दू भाषा माध्यमेन वक्तुं न शक्नोति। यतोहि अत्र किं भवति, हिंदी भाषा एव उच्यते। उर्दू शब्दाः तत्र 100% न भवन्ति। यथा उर्दू भाषा अन्येषु देशेषु उच्यते तथा ते न वदन्ति। ततः सः प्रसन्नः जातः यत् एवमेव भवेत्। अस्तु, इदानीं मुख्यम् उद्देश्यम् अहम् उक्तवान् यत् अभ्यासकक्षायाः महत्त्वम् अस्ति। सर्वे आगच्छन्तु, सर्वेषाम् अभ्यासः भवति। आयान्तु। अग्रे मध्यमपुरुषस्य प्रयोगाः सन्ति। यत्र सरलमेव अस्ति। त्वम् अपठः, युवाम् अपठतं, यूयम् अपठत इति प्रयोगः भविष्यति। केवलम् उदाहरणरूपेण वाक्यपञ्चकं वदामः, अन्यत् सर्वं भवन्तः करिष्यन्ति। इदानीं पुस्तकं प्रायः ततः शृङ्गेरीतः अपि आगन्तुं किं नाम प्रारब्धा। अद्य एकस्य महोदया सूचना आगच्छति, सा पुस्तकं प्राप्तवती मुम्बईनगरे। अतः शीघ्रमेव भवतां सर्वेषामपि पार्श्वे पुस्तकं भविष्यति। अस्तु, अग्रे क्रमः अस्ति। जबलपुरतः अंजु महोदया, उत्तरं वदतु। यथा त्वं रामायणम् अपठः। वदति वा भवती? न, तस्य ध्वनिः उद्घाटितं न भवति। अस्तु, वदतु। जी, युवां काव्यम् अपठतः अपठन्। यूयं काव्यम् अपठत। अपठतः। युवं साहित्यम् अपठतः। युवां समाचारम् अपठन्। अपठन्। त्वं गीताम् अपठताम्। अपठः, त्वं गीताम् अपठः। अच्छा, भैया सभी में अपठा लेना है? नहीं, ऐसा वचन पश्यन्तु। अपठः इति एकवचने, अपठतं द्विवचने, अपठत बहुवचने।
अर्थात त्वं युवां यूयं। त्वम् अस्ति चेत् अपठः, युवाम् इति अस्ति चेत् अपठतं, यूयम् इति लिखितम् अस्ति चेत् अपठत। एवम् अस्य प्रयोगाः भविष्यन्ति। आम्, अहं प्रश्नं करोमि, उत्तरं वक्तव्यम्, अथवा अत्र एकवारं पश्यन्तु। अद्य अस्य एव अभ्यासं करिष्यामः। पश्यन्तु, अत्र अपठम्, अपठाव, अपठाम इति लिखितम् अस्ति। अपठम् इत्युक्ते उत्तमपुरुषे एकवचने अहं ग्रन्थम् अपठम्, अहं तत्त्वार्थसूत्रम् अपठम्, एवम् अहम् इष्टोपदेशम् अपठम्, एवं वक्तव्यम्। अपठाव, आवाम्, आवां किम् अपठाव, आवाम् अत्र लिखितम् अस्ति दर्शनम् अपठाव, ज्योतिषम् अपठाव, व्याकरणम् अपठाव, एवं। वयम् अपठाम, वयं किं किम् अपठाम, वयं नाटकानि अपठाम, वयं तत्र साहित्यम् अपठाम, वयं इतोपि आङ्ग्लम् अपठाम, गणितम् अपठाम, एवम् अत्र भवति। अस्तु, भवन्तः सर्वेपि अत्र पूर्तिं करिष्यन्ति इति मम विश्वासः अस्ति। अत्र मिश्रितः अभ्यासः अपि अस्ति, तदपि करिष्यन्ति। इतः पूर्वम् अहम् इदानीं सम्भाषणरूपेण किमपि कर्तुं वाञ्छामि, प्रश्नोत्तराणि कर्तुं वाञ्छामि। अतः अत्र स्थापयामि। पश्यन्तु, सर्वैः उत्तरं वक्तव्यम्। अहं यस्य नाम गृह्णामि सः वदतु। संवादरूपेण एव प्रश्नं करोमि। वाक्यत्रयं वाक्यचत्वारि वा सर्वानपि पृच्छामि क्रमशः। अस्तु, सर्वप्रथमं कः वदिष्यति? जी मैं बोलना चाहूंगी भाई साहब। अस्तु, अहं प्रश्नं करिष्यामि, भवती उत्तरं वदतु। आम्, प्रश्नः अस्ति, त्वम् अद्य किम् अपठः? त्वम् अद्य किम् अपठः? अहम अद्य संस्कृत व्याकरण अपठम। व्याकरणं, संस्कृत व्याकरणं व्याकरणम अहम अपठम्। अद्य संस्कृत व्याकरणम अपठम। शोभनं, शोभनम्। अग्रे वदति अत्र कः? क्रमशः वदन्तु नाम। लक्ष्मी महोदय वदति, अद्य त्वं किम् अखादः? अद्य अहं रोटी पनीर रोटिकां, खादा रोटिकाम् खादाम अखादम्, अखादम रोटिकाम् अखादम अखादम्, एवं। मनीषा महोदय वदति, जी प्रश्नः, भैया। भवती प्रातः कुत्र अगच्छत्? अहं प्रातः काले मन्दिरम् अगच्छम्। शोभनम्, अहं प्रातः काले मन्दिरम् अगच्छम्। श्यामल महोदय उत्तरं वदति, भवती किम् अलिखत्, क्षम्यतां, भवती अद्य किम् अलिखत्? किमपि लिखति, अलिखत् वा? अहम् अद्यपि संस्कृत व्याकरणं लिखत्। अलिखम्, अलिखम्, माफ कर, अहं संस्कृतव्याकरणम् अलिखम्। अस्तु, विलास महोदय, भवान् रविवासरे दूरदर्शनम् अपश्यत् वा? पुनः वदतु एकवारं। भवान् रविवासरे दूरदर्शनम् अपश्यत् वा? न, न, अहं रविवासरे दूरदर्शनं न अपश्यम्, न अपश्यम्, एवं वक्तव्यम्। अभिलाषा महोदय, जी, भवती कुण्डलपुर तीर्थम् अपश्यत् वा? आम्, अहं कुण्डलपुर नगरे अपश्यम्। कुण्डलपुर तीर्थम् अपश्यम्। शोभनम्। अग्रे परिधि महोदय वदति। जी भैया जी। त्वं जलम् अपिबः वा?
जी भैया जी, वापस बोलिए एक बार। किम त्वम जलम अपिबः वा? ना अहम जलम न अपीबम। शोभन, अहम जलम न अपिबम। अस्तु, अग्रे वदति अत्र, तस्य नाम इदानीं न उच्चारितं। ज्योति महोदया, ज्योति जैन महोदया वदति। जी भैया जी। हाँ, त्वम् अद्य किम् अपठः? अहम अद्य संस्कृत व्याकरणम् अपठम्। संस्कृत व्याकरणम् अपठम्। एवं वयं प्रयोगं कर्तुं शक्नुमः। अहं किं किम् अकुर्वम्, अकर्वम्। अहं जयपुरम् अगच्छम्, अहं ग्रन्थम् अपठम्, अहं दर्शनम् अकर्वम्, अथवा अहम् एकक्षणम् अपश्यम्, अहं मुनिराजम् अपश्यम्, अहं जिनेन्द्रदेवम् अपश्यम्, अहम् आर्चम्, तत्र तु अर्चयत् इति आर्चम् इति भविष्यति, तथापि तत्तु कठिनं भविष्यति इदानीम्। इतोपि अन्येपि धातवः सन्ति। अहं ग्रामम् अगच्छम्, अहं नदीतीरम् अगच्छम्, अहं निर्झरं द्रष्टुम् अगच्छम्, एवं वक्तुं शक्नुमः। इतोपि बहुवचने वदामः चेत् वयं आपणम् अगच्छाम, वयं गतदिवसे तत्र शॉपिंग मॉल इति भवति, मॉल अगच्छाम। तत्र मॉल इत्युक्ते संस्कृते किं भवति? तर्हि आपणमेव भवति प्रायः, आपणमेव अस्ति प्रायः, तत् वक्तुं शक्यन्ते। आधुनिक आपणं वर्तते, पुरातनं नास्ति। अस्तु, एवं अभ्यासः भवति। अग्रे अद्यतनगृहकार्यं किं? ध्वनि मतलब पढ़ रहे हैं। पुनः पृच्छतु, ध्वनि स्पष्टं नास्ति। अपठतः मतलब हम पढ़ रहे हैं। न, अपठत माने पढ़े, भूतकाल। भूतकाले अच्छा। हमने ऐसा किया, हमने पुस्तक पढ़ी, हमने और ग्रंथ पढ़ा। पठतः मतलब पढ़ रहे हैं, पठति, पठतः, पठन्ति, ये पढ़ रहे हैं। पढ़ रहे हैं। पठतः मतलब हो गया है, वो पूरा हो गया। हाँ, तत्कार्यं जातं, तथा वक्तव्यम्। तु अद्यतनगृहकार्यम् अस्ति। अभ्यासपूर्तिः तु किं भवति तत्, भवतां पार्श्वे येषां पार्श्वे पुस्तकानि आगतानि ते पूरयन्ति एव। अहं किञ्चित् भाषणाय तत्र ददामि, है न, सम्भाषणाय तत्र वदामि। नववाक्यानि वक्तव्यानि, भूतकाले नववाक्यानि वक्तव्यानि सन्ति। नववाक्येषु नवकर्तापदानि, कर्तृपदानि भवेयुः। कः कः? अहम्, आवां, वयं, त्वं, युवां, यूयं, पुनः अन्यत् किमपि भवितुं शक्नोति। एकवचनं, द्विवचनं, बहुवचनं, प्रथमपुरुषे। तथा कस्यापि धातुः प्रयोगः भवतु, एक ही धातु का प्रयोग करें ऐसा नियम नहीं है। 9 वाक्य आपको बना करके प्रयोग करने हैं, जिसमें 9 कर्ता आने चाहिए। 10 भी कर सकते हैं, अतिरिक्त भी हो सकता है, लेकिन न्यूनातिन्यूनं 9 वाक्यानि वक्तव्यानि तत् वक्त्वा। येषां भाषणे कठिनं भवति, कदाचित् ते लिखित्वा वक्तुं शक्नुवन्ति, अथवा प्रयासं कुर्वन्तु, साक्षात् वदन्तु। दोषः भवति चेत् नास्ति चिन्ता, न कोऽपि पश्यति अन्यः, वयमेव तत्र स्मः, शनैः शनैः वयं सर्वं ज्ञास्यामः। अस्तु, इदानीं समयः जायते, अतः एतावत्पर्यन्तमेव अद्य वयं पठामः। पुनः इदानीं ग्रन्थाभ्यासाय आदरणीयं महोदयं वदामि।